ॐ चैतन्यकानीफनाथाय नमः ॐ चैतन्यकानीथाय नमः ॐ चैतन्यकानीथाय नमः चैतन्यकानिय नमः ॐ चैतन्यकाय नमः ॐ चैतन्यकाय नमः चैतन्यकाफ ना चैतन्यकानीथाय नमः ॐ चैतन्यकानीथाय नमः ी फ नमः ॐ चैतन्यकानिफ नाय नमः चैतन्यकानीफ नाथा चैतन्यकाफ नाय नमः ॐ चैतन्यकानीथाय नमः ॐ चैतन्यकानीथाय नमः

चैतन्यकाफ नाय नमः ॐ चैतन्यकानीथाय नमः ॐ चैतन्यकानीफनाथाय नमः चैतन्यकानीथाैतन्यकानीथाय नमः ॐ चैतन्यकाफनाथाय नमः चैतन्यकाफनाथाय नमः ॐ चैतन्यकानिफ नाय नमः चैतन्यकानीफनाथाय नमः न्यकानिफ नाथा चैतन्यकानिफनाथाय नमः ॐ चैतन्यकानीथाय नमः ॐ चैतन्यकानीथाय नमः

ीफनाथाय चैतन्यकानिफ नाथाय नमः ॐ चैतन्यकानीफ नाथा

ीफनाथाय नमः ॐ चैतन्यकानिफनाथाय नमः ॐ चैतन्यकानीफ चैतन्यकानीथाय नमः ॐ चैतन्यकानिफनाथाय नमः ॐ चैतन्यकानिफनाथ कानिफनाथाय नमः ॐ चैतन्यकानीथाय नमः चैतन्यकाथाय नमः ॐ चैतन्य थाय नमः ॐ चैतन्यकाफनाथाय नमः ॐ चैतन्यकाफ थाय नमः ॐ चैतन्यकाफ नाय नमः चैतन्यकानीफ नाथाय नमः थाय नमः ॐ चैतन्यकाफ नाय नमः ॐ चैतन्यकाफ नाय नमः ॐ चैतन्य कानिफ नमः ॐ चैतन्यकानीथाय नमः ॐ चैतन्यकाफनाथाय नमः ॐ चैतन्य कानिफनाथाय नमः ॐ चैतन्यकानीथाय नमः ॐ चैतन्यकाफ नमः ॐ चैतन्य

ीपनाथाय नमः ॐ चैतन्यकाय नमः ॐ चैतन्यकाय नमः ॐ चैतन्य कानिपनाथाय नमः ॐ चैतन्यकानिपनाथाय नमः ॐ चैतन्यकानिपनाथाय थाय नमः ॐ चैतन्यकाफनाथाय नमः ॐ चैतन्यकाफ नाय नमः ॐ चैतन्य ीफनाथाय नमः ॐ चैतन्यकानिफनाथाय नमः ॐ चैतन्यकाफ ना ीफनाथाय नमः ॐ नमः ॐ चैतन्यकानीथाैतन्यकानीथाय नमः

चैतन्यकानीथाय नमः ॐ चैतन्यकानि चैतन्यकानीफनाथ थाय नमः ॐ चैतन्यकाय नमः चैतन्यकाय नमः ॐ चैतन्य थाय नमः ॐ चैतन्यकाफ नमः ॐ चैतन्यकानिफ थाय नमः ॐ चैतन्यकाफ नाय नमः ॐ चैतन्यकाफ नाय नमः ॐ चैतन्य